नमस्कारः नेटबीन्स उपयुज्य GUI रचना इति विषयस्य पाठार्थं स्वागतम् पाठेऽस्मिन् वयं नेटबीन्स इत्यस्य आकर्षकं सौलभ्यमेकं पश्यामः तत्तु अस्य GUI बिल्डर इति GUI रचनार्थं नेटबीन्स किं प्रददाति इदं युष्माकं what you see is what you get डिजाइनर इतीदं GUI रचनार्थं कल्पयति इदं सुलभतया युष्माकं लेआउट रचयितुं ड्रैग एंड ड्रॉप कंपोनेंट्स् इतीमानि प्रददाति इदं तु AWT अपि च स्विंग कंपोनेंट्स् इत्येतैः युक्तेन कंपोनेंट पैलेट इत्यनेन च युक्तं वर्तते कानिचन क्षणेषु वयं विजुअल एडिटर इतीदमुपयुज्य सम्पूर्णं GUI एप्लिकेशन एकं रचयन्तः स्मः तदर्थमहं लिनक्स ऑपरेटिंग सिस्टम उबुन्तु 1104 नेटबीन्स IDE 711 इतीमे उपयुञ्ज्महे संस्थापनाविषयार्थं पूर्वतनपाठम् अनुसरन्तु पाठेऽस्मिन् वयं फॉर्म एडिटर सोर्स एडिटर पैलेट इंस्पेक्टर प्रॉपर्टीज फीचर्स अपि च इवेंट हैंडलर्स विषयान् ज्ञास्यामहे कंपाइल तथा रन कर्तुमपि ज्ञास्यामहे अकाउंट बैलेंस एप्लिकेशन इत्यनेन पाठमिदं प्रारम्भं कुर्मः अस्मिन् एप्लिकेशन मध्ये अस्माभिः अकाउंट इत्यस्मै अमाउंट क्रेडिटेड अपि च अकाउंट इत्यस्मात् अमाउंट डेबिटेड च इन्पुट करणीयम् आभ्यां फाइनल बैलेंस इतीदं शोधयामः एकं चित्रमपि संयोज्य एप्लिकेशन इतीदं सुन्दरं कुर्मः ऊर्ध्वभागे मेन्यू बार इतीदं च शीघ्रोपयोगार्थं योजयामः तदर्थं शीघ्रमेव नेटबीन्स प्रति गत्वा प्रकल्पं रचयामः फाइल मेन्यू इत्यस्मात् न्यू प्रोजेक्ट इतीदं चिनोतु अपि च जावा एप्लिकेशन इतीदम् अग्रे नेक्स्ट नुदतु प्रकल्पाय नाम ददातु अहं तु अकाउंट बैलेंस इति नाम ददामि मेन क्लास न रचयतु परन्तु मेन प्रोजेक्ट इति व्यवस्थापयतु फिनिश नुदतु तत् युष्माकं IDE मध्ये प्रकल्पं रचयति अधुना फाइल प्रति गत्वा फाइल मेन्यू इत्यस्मिन् न्यू फाइल इतीदं चिनोतु कैटेगरीज़ मध्ये स्विंग GUI इतीदं चिनोतु अपि च JFrame फॉर्म इतीदं फाइल टाइप मध्ये नेक्स्ट नुदतु अहमिदं अकाउंट बैलेंस इति कथयामि भवन्तः इच्छानुसारं नाम दातुं शक्नुवन्ति फिनिश करणानन्तरं मेन डिजाइन एरिया इतीदं प्रति गमिष्यति GUI बिल्डर इतीदं सम्यक् ज्ञास्यामः दक्षिणे भागे पैलेट इतीदमस्ति इदं तु प्री इन्स्टॉल्ड स्विंग अपि च AWT कंपोनेंट्स् इत्येतैः युक्तं वर्तते पैलेट इत्यस्य अधोभागे प्रॉपर्टीज विंडो वर्तते इदं तु कंपोनेंट्स् इत्येतेषां प्रॉपर्टीज दर्शयति वामपार्श्वे अत्र नेविगेटर अथवा इंस्पेक्टर वर्तते तत्तु फ्रेम मध्ये योजितानि कंपोनेंट्स् इतीमानि दर्शयति अत्र डिजाइन मोड मध्ये वर्कस्पेस यदस्ति तस्य ऊर्ध्वभागे सोर्स बटन वर्तते भवन्तः तस्योपरि यदा नुदन्ति तदा सोर्स कोड प्रति गमिष्यन्ति यदा भवन्तः कंपोनेंट्स् योजयन्ति तदा तस्य सोर्स कोड प्रति गमिष्यन्ति अपि च सोर्स मध्ये अत्र योजयन्ति डिजाइन मोड प्रति गच्छामः अद्योपयुज्यमानानि कंपोनेंट्स् पश्यामः कानिचन कंपोनेंट्स् पैलेट इत्यस्मात् गृह्णन्ति तस्योदाहरणानि बटन्स लेबल्स पैनल्स टैब्ड पेन इत्यादीनि अधुना पैलेट इत्यस्मात् स्विंग कंटेनर मध्ये टैब्ड पेन चिन्वन्तु टैब्ड पेन चिनोतु फॉर्म इत्यस्योपरि नुदतु इदं युष्माकं टैब्ड फ्रेम एकं प्रददाति मूषकमुपयुज्य गात्र परिवर्तनं कर्तुं शक्नुवन्ति अधुना पैलेट प्रति गत्वा पैनल चिनोतु पुनः फ्रेम इत्यस्योपरि नुदतु भवद्भ्यः तदेकं टैब ददाति प्रत्यागच्छतु अन्यदेकं पैनल चिनोतु फॉर्म इत्यस्योपरि पुनः नुदतु अनेन भवद्भिः द्वे टैब्स प्राप्ते अधुना भवन्तः टैब इत्यस्योपरि डबल क्लिक द्वारा अथवा राइट क्लिक द्वारा एडिट टेक्स्ट इत्यनेन रीनेम कर्तुं शक्नुवन्ति अहं प्रथमं टैब इतीदं इमेज इति अपि च द्वितीयं बैलेंस इति रीनेम करोमि अधुना पैलेट प्रति आगत्य स्विंग कंट्रोल्स मेन्यू इत्यस्मात् लेबल्स योजयामः स्विंग कंट्रोल्स इत्यस्मात् लेबल इतीदं चिनोतु भवतां फॉर्म मध्ये योजयतु अस्माकं प्रकल्पार्थं 6 लेबल्स आवश्यकानि वयमधुना 6 लेबल्स योजितवन्तः
भवन्तः क्लिक् कृत्वा यथास्थानं स्थापितुं प्रभवन्ति मूषकस्योपयोगं तदर्थं कुर्वन्तु अधुना लेबल इत्यस्योपरि अक्षराणि परिवर्तितुं तस्योपरि डबल क्लिक् अथवा राइट क्लिक् करोतु तत्र एदित् टेक्स्ट् इति विकल्पं चिनोतु लेबल्स् इतीमानि रीनेम करवाम अहं प्रथमं इनिशियल अमाउंट इति द्वितीयं क्रेडिट अमाउंट इति च कथयामि तृतीयं तु डेबिट अमाउंट इति अपि च चतुर्थं बैलेंस इति प्रारम्भे इनिशियल अमाउंट इतीदं ₹5000 इति लिखाम यदा वयं बैलेंस शोधयाम तदा अस्मिन् लेबल मध्ये योजयाम तत्पर्यन्तम् अधुना वयम् अत्र नक्षत्रचिह्नानि लिखाम अधुना पैलेट प्रति आगच्छतु टेक्स्ट् फील्ड एकं चिनोतु क्रेडिट अमाउंट अपि च डेबिट अमाउंट अनयोः पुरस्तात् एकैकं स्थापयतु टेक्स्ट् फील्ड स्थानानि रिक्तानि स्थापनीयानि अहम् एदित् टेक्स्ट् कृत्वा अत्रत्यानि अक्षराणि निष्कासयामि मूषकमुपयुज्य गात्रपरिवर्तनं करोमि एतत् कार्यानन्तरं पैलेट प्रति गम्यताम् तत्र बटन इतीदं गृह्यताम् भवतां फ्रेम इत्यस्याधः तत् स्थापयतु तस्य लेबल इतीदमपि राइट क्लिक् द्वारा परिवर्तितुं शक्नुमः एदित् टेक्स्ट् चित्वा गेत् बैलेंस इति नाम ददातु इदमेव अस्माकं गुइ वर्तते अधुना इमेज टैब गत्वा चित्रमेकं योजयाम तत्कर्तुं पैलेट प्रति गम्यताम् अन्यदेकं लेबल चित्वा पैनल इत्यस्योपरि स्थापयतु अधुना प्रॉपर्टीज़ विंडो इत्यस्मात् पैलेट इत्यस्याधः आइकॉन प्रॉपर्टी इतीदं शोधयतु तत्पुरस्तात् विद्यमानं बिन्दुत्रयं नुदतु आइकॉन प्रॉपर्टीज़ विंडो उद्घटते अत्र एक्स्टर्नल इमेज विकल्पं चिनोतु पुनः बिन्दुत्रयं नुदतु स्थाप्यमाणचित्रार्थं शोधयतु अहं चित्रमिदं स्वीकृतवान् अस्मि ओक नुदामि मूषकमुपयुज्य यथास्थाने स्थापयामि अत्र विद्यमानानि अक्षराणि निष्कासयितुं शक्नुमः तदर्थं डबल क्लिक् कृत्वा डिलीट करोतु अधुना वयं चित्रमिदं स्थापितवन्तः अधुना अस्माकं गुइ इत्यस्मै मेन्यू एकं योजयाम पैलेट प्रति गम्यताम् स्विंग मेन्यूस् मध्ये विद्यमानं मेन्यू बार चिनोतु मेन्यू बार चित्वा पैनल इत्यस्य ऊर्ध्वभागे नुदतु डिफॉल्ट् रूपेण फाइल अपि च एदित् इति द्वे वर्तेते एदित् इत्यस्योपरि डबल क्लिक् कृत्वा हेल्प् इति रीनेम करोतु फाइल मध्ये सबमेन्यू अपि योजयितुं शक्नुमः अधुना वामे विद्यमाने इन्स्पेक्टर अथवा नेविगेटर इत्यस्मिन् ज्मेन्यु1 इत्यस्योपरि राइट क्लिक् करोतु अद्द् फॉर्म पैलेट विकल्पं चिनोतु मेन्यू आइटम इत्यस्योपरि नुदतु तत् मेन्यू आइटम एकं योजयति भवन्तः तत् एक्सिट् कर्तुं रीनेम कर्तुं शक्नुवन्ति अधुना वयं फाइल मेन्यू इत्यस्यान्तः सबमेन्यू एकं संयोज्य रीनेम कृतवन्तः अधुना अस्माकं गुइ इतीदं सम्पूर्णमिति भाति अधुना तस्य प्रीव्यू पश्याम प्रीव्यू डिजाइन बटन इत्यस्योपरि नुदतु तदस्माभिः कृतं कार्यं दर्शयति किन्तु बटन्स् कार्याणि कुर्वन्ति न सन्ति यदा अस्माभिः कोड युज्यते तदा सर्वाणि तानि कार्याणि कुर्वन्ति प्रिव्यू इतीदं समापयतु कोड योजनात् पूर्वे एव इन्पुट टेक्स्ट् फील्ड्स् इत्यस्मै सम्यक् वेरिएबल नामानि दातव्यानि बैलेंस टैब प्रति गम्यताम् अस्मै सम्यक् वेरिएबल नाम दातव्यम् इन्स्पेक्टर मध्ये JTextField1 इत्यस्योपरि राइट क्लिक् करोतु चेंज वेरिएबल नेम चिनोतु वेरिएबल नाम क्रेडिट अमाउंट इति परिवर्तताम् ओक नुदतु
डिजाइन मोड मध्ये टेक्स्ट फील्ड इत्यस्य उपरि राइट क्लिक कृत्वापि इदं कर्तुं शक्नोति चेंज वेरिएबल नेम स्वीकरोतु तथा तं डेबिट अमाउंट इति परिवर्तताम् ओके नुदतु अन्तिमं लेबल इतीदमहम् अर्थात् नक्षत्रचिह्नयुक्तानि रिजल्ट् बैलेंस इति कथयामि चेंज वेरिएबल नेम विकल्पं पुनः चिनोतु वेरिएबल इतीदं रिजल्ट् बैलेंस इति परिवर्तताम् ओके नुदतु एप्लिकेशन् कार्यविधानार्थं कोड पश्याम इदं मम सैम्पल कोड वर्तते क्रेडिट अमाउंट इत्यस्मात् गेत् टेक्स्ट् कर्तुमहम् इच्छामि गेत् टेक्स्ट् इतीदं डेबिट अमाउंट इत्यस्मात् च बैलेंस इतीदं गणयित्वा तन्मूल्यं रिजल्ट् बैलेंस मध्ये निक्षिपतु कोड इतीदं कॉपी कुर्मः IDE प्रति गच्छामः गेत् बैलेंस इत्यस्योपरि राइट क्लिक करोतु इवेंट्स् एक्शन्स् अपि च एक्शन परफॉर्म्ड विकल्पानि चिन्वताम् इदं युष्मान् कोड इत्यस्य सेक्शन प्रति आनयति तत्र बटन प्रेस् इत्यस्य अर्थं कोड लेखनीयं पेस्ट् करणीयं वा भवति अहमत्र पूर्वे कॉपी कृतं कोड इतीदं पेस्ट् करोमि कोड इतीदं सेव् कृत्वा डिजाइन मोड प्रति गमिष्यामः व्यवस्थाम् एक्सिट् कर्तुम् अधुना कोड योजयाम मेन्यु ऐटम् एक्सिट् इत्यस्य उपरि राइट क्लिक करोतु इवेंट्स् एक्शन एक्शन परफॉर्म्ड इतीमानि चिनोतु इदं सोर्स मोड प्रति आनयति अधुना वयं व्यवस्थाम् एक्सिट् कर्तुं कोड लिखामः तत्तु सिस्टम् डॉट एक्सिट् पेरेन्थिसिस् मध्ये 1 इत्यस्ति कोड इतीदं सेव् कृत्वा डिजाइन मोड प्रति गमिष्यामः एक्सिट् मेन्यु ऐटम् इत्यस्य अर्थं शॉर्टकट च लिखामः अत्र शॉर्टकट विकल्पस्योपरि डबल क्लिक करोतु उद्घाट्यमाने विंडो मध्ये कीलके ददातु Q अपि च कंट्रोल इति ओके नुदतु एवं वयं कंट्रोल Q इतीदं व्यवस्थायाः बहिरागन्तुं शॉर्टकट दत्तवन्तः अस्माकं एप्लिकेशन् अधुना समाप्तः F6 नोदनेन व्यवस्थां रन् कुर्मः मेन क्लास इतीदं रन् कर्तुं स्वीकृतं वर्तते ओके नुदतु अत्र अस्माकं GUI दृश्यते तत् परीक्षामहे बैलेंस tab प्रति गम्यताम् क्रेडिट अमाउंट इतीदं ₹300 इति पूरयतु अपि च डेबिट अमाउंट इतीदं ₹200 इति गेत् बैलेंस नुदतु बैलेंस मध्ये सम्यगुत्तरं प्राप्तमस्माभिः व्यवस्थाम् एक्सिट् करवाम फाइल मेन्यु गत्वा एक्सिट् नुदामि वयं कंट्रोल Q नोदनेनापि बहिरागन्तुं शक्नुमः समाप्त्यनन्तरं स्वाभ्याससमयः टेम्परेचर कन्वर्टर इति व्यवस्था अस्माभिः साधनीया टैब्स् द्वयं स्वीकृतं पूर्ववन् मया प्रथमं सेंटिग्रेड टु फारेनहाइट तथा द्वितीयं फारेनहाइट टु सेल्सियस् इति अनेन इन्पुट टेम्परेचर स्वीकरणीयम् तथा कन्वर्टर टेम्परेचर दर्शनीयम् ऊर्ध्वभागे फाइल अपि च हेल्प् युक्तं मेन्यु बार अप्यवश्यकम् व्यवस्थायाः बहिरागन्तुं फाइल मेन्यु मध्ये एक्सिट् ऐटम् अप्यवश्यकम् तत्तु शॉर्टकट युक्तं भवेत् अहमिदं पूर्वे एव कृतवान् अस्मि तत् कथं दृश्यतेति पश्याम अहम् अधुना इदं रन् करोमि इदं मम GUI वर्तते अधुना इन्पुट टेम्परेचर इतीदं -40 सेल्सियस् इति ददामि अपि च गेत् फारेनहाइट नुदामि सम्यक् निरीक्षितम् उत्तरं प्राप्तमस्माभिः बहिरागन्तुं शॉर्टकट कीलकस्य उपयोगं कुर्मः कंट्रोल X नोदनेन व्यवस्थाम् एक्सिट् कुर्मः शॉर्टकट अनेन यशस्वीरूपेण वयं बहिरागतवन्तः विवरणार्थं लिंक मध्ये स्थितं चलच्चित्रं पश्यताम् तत् स्पोकेन ट्यूटोरियल् प्रोजेक्ट इतीदं विवृणोति भवतः कृते उत्तमं बैंडविड्थ नास्ति चेत् तदवचित्य द्रष्टुं शक्नोति स्पोकेन ट्यूटोरियल् प्रोजेक्ट इतीदं पाठमिमम् उपयुज्य कार्यशालां चालयति ऑनलाइन टेस्ट मध्ये उत्तीर्णतां प्राप्तवद्भ्यः प्रमाणपत्रमपि ददाति
अधिकविवरणार्थं contact@spoken-tutorial.org इत्यत्र लिखन्तु स्पोकेन ट्यूटोरियल् प्रोजेक्ट इतीदं तल्क् तो a टीचर इति परियोजनायाः भागः अस्ति राष्ट्रियसाक्षरता मिशन आईसीटी म्हृद् भारतसर्वकारः इत्यनेन समर्थितमस्ति अधिकविवरणं spoken tutorial.org/nmeict intro इत्यत्रोपलभ्यते पाठस्यास्य कर्तारः IT फोर चङ्गे भाषान्तरकारः प्रवाचकश्च विद्वान् नवीन् भट्टः उप्पिनपत्तनं धन्यवादाः